वयं गतवर्गे षोडश अध्यायस्य श्लोकान् एव वयं पठितवन्तः। तत्र 12 श्लोकपर्यन्तं वयं तत्र अध्ययनं कृतवन्तः। तदा अवशिष्टश्लोकानाम् अध्ययनं वयम् इदानीं कुर्मः। तत्र इदानीं तस्य दर्शनं भवति इति अहं चिन्तयामि। श्लोकान् भवन्तः द्रष्टुं शक्नुवन्ति खलु इदानीं? पश्यामि। उत्तमं, धन्यवादाः। तदा 12 पर्यन्तं वयं दृष्टवन्तः। तदा इदानीं 13 श्लोकः अस्ति। वयं तं श्लोकम् इदानीं वयं पश्यामः। प्रथमं श्लोकपठनं कुर्मः, तदनन्तरम् अर्थविषये चिन्तनं कुर्मः। इदमद्य मया लब्धम् इदं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे इदमस्तीदमपि मे भविष्यति पुनर्धनम्। पुनः अपि श्लोकं पठामः। इदमद्य मया लब्धम् इदं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम्। सर्वे भवन्तः म्यूट् मध्ये चेदपि भवन्तः अपि श्लोकं पठित्वा पश्यन्तु। इदमद्य मया लब्धमिमं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम्। पश्यतु, अत्र पदच्छेदः इदमद्य, इदम् अद्य मया लब्धमिमं, लब्धम् इमं प्राप्स्ये मनोरथम् इदमस्तीदमपि, इदम् अस्ति इदम् अपि, इदम् अस्ति इदम् अपि मे भविष्यति पुनर्धनम्, भविष्यति पुनः धनम्, पुनर्धनम्, पुनः धनम्। पदार्थः मया इत्युक्ते अहम् एतत् सर्वं प्राप्नोमि इत्यर्थे। अहम् अथवा मया चेत् तृतीय उपयोगं कृतवन्तः, मया लब्धम् इति कारणेन। अथवा अहं प्राप्तवान्, अहं प्राप्तं, किं किं मया प्राप्तम्, अहं प्राप्तवान् किं किम्, इदम् एतत्, प्राप्स्ये प्राप्स्यामि इत्यर्थः। प्राप्स्यामि तत्र मुद्रणे दोषाः जाताः अस्ति। प्राप्स्ये इत्युक्ते अहं प्राप्स्यामि, अग्रे प्राप्नोमि इत्यर्थः। इदानीम् एतावत् प्राप्तम्, अनन्तरम् इतोपि प्राप्स्यामि,
एवमेव मनोरथं मनसः अभीष्टं मनसः इच्छा मनसि एकैकचिन्तनम् आगच्छति किल अस्माकं सर्वेषां सदा सर्वदा जीवनं कथम् अग्रे गच्छति इत्युक्ते बालकः भवतु युवकः भवतु वृद्धः भवतु सदा सर्वदापि किं भवति एतत् सर्वं प्राप्तम् एतावत् अहं सम्पादितवान् एतत् मम अस्ति अनन्तरम् इतोपि अहं प्राप्स्यामि अहम् इतोपि बहु प्राप्तुं प्रयत्नं करोमि इदम् अस्ति इदमस्ति इत्येव अर्थः इदमपि इतोपि यदस्ति तद् सर्वं ममेव इति अर्थः मे मह्यं भविष्यति इतोपि अग्रे यद्यद् अस्माकं दृष्टिपथे पतति तत्सर्वमपि तदहं प्राप्स्यामि एतदहं प्राप्स्यामि एतदहं सम्पादयामि अहम् एतावत् सर्वमपि मदीयं करिष्यामि इत्यादि चिन्तनं पुनः पुनः अग्रे अहम् एतदपि प्राप्स्यामि इदानीं यदस्ति पूर्वं यत् प्राप्तवान् इतोपि अहं प्राप्स्यामि धनम् इत्युक्ते वित्तम् सर्वविध धनमपि इदानीं पदानां ज्ञानम् अभवत् प्रत्येकं पदानि वयं दृष्टवन्तः अग्रे पश्यतु अन्वयः मया अद्य इदं लब्धम् इमं मनोरथं प्राप्स्ये मे इदं धनम् अस्ति पुनः अपि इदं भविष्यति इति तस्य अन्वयः मया अद्य इदं लब्धम् इमं मनोरथं प्राप्स्ये मे इदं धनम् अस्ति पुनः अपि इदं भविष्यति सामान्य तात्पर्यं किमस्ति अहम् अद्य एतावत् धनं प्राप्तवान् इदमद्य मया लब्धम् अनन्तरम् इमं प्राप्स्ये मनोरथम् अहमद्य एतावत् धनं प्राप्तवान् एतद् यत् च मम मनसः अभीष्टं तदपि अहं प्राप्स्यामि प्राप्नोमि अथवा अग्रे प्राप्स्यामि इदमस्ति इदमपि मे भविष्यति पुनर्धनम् मम समीपे तत्रापि मुद्रणदोषः अस्ति समीपे इति आगतमस्ति तत्र अहं प्राप्नोमि मम समीपे एतावत् धनम् अस्ति अग्रे अपि अधिकं सम्पादयामि पश्यतु सर्वदा अपि एवमेव चिन्तनानि भवन्ति इत्यर्थः इदमद्य मया लब्धम् इदं प्राप्स्ये मनोरथम् इदमस्ति इदमपि मे भविष्यति पुनर्धनम् एतावत् सर्वं मम हस्ते अस्ति अहम् अद्य पर्यन्तम् एतावत् पर्यन्तम् एतावत् धनम् अहं प्राप्तवान् धनं वा भवतु गृहं वा भवतु भूमि वा भवतु पुत्रपौत्रादिकं वा भवतु यद्यत् मम अस्ति इति अहं चिन्तयामि तत्र समग्रविषयेषु अस्माकं चिन्तनं गच्छेत् अहमद्य एतावत् प्राप्तवान् एतत् सर्वम् ऐश्वर्यम् एतत् सर्वं धनं यद्यद् मम इति अहं वदामि वित्तकोशे विद्यमानं तद् मम एव भूमिरूपेण यदस्ति तत् मम एव गृहं यदस्ति तत् मम एव अनन्तरम् अन्यत्र विदेशेषु किं किम् अस्ति तत् मम एव
സ്വദേശേ കിം കിം അഹം സമ്പാദിതവാൻ മമ നാംനി തത്ര രജിസ്റ്റർ കൃത്വ സ്ഥാപിതവാൻ അസ്മി തത് സർവം പഞ്ചീകരണം കൃത്വ യദ് യദ് സ്ഥാപിതമസ്തി തത് സർവം മമ ഏവ. വസ്തുതയാ ബഹൂനാം ജീവനെ കഥം ഭവതി തസ്യ ഉപയോഗമപി തേ ന കുർവന്തി കദാചിത് തേഷാം ദർശനമപി ന ഭവതി തസ്യ ഉപയോഗः अन्ये केऽपि कुर्वन्ति अथवा केऽपि न कुर्वन्ति तस्य नाशः एवमेव जायमानं स्यात्. तदापि अस्माकं मनसि किमस्ति विचारः, इदमद्य मया लब्धम्, अहम् अद्य एतावत् प्राप्तवान् अस्मि, एतावत् मम एव अस्ति इति एक विचारः अस्माकम् अन्तरङ्गे भवति. अनन्तरम् इमं प्राप्स्ये मनोरथम्, एतद् यच्च मम मनसः अभीष्टं मम मनसि अस्ति, इतोपि कस्मिन्नपि वयसि भवतु तदापि अस्माकम् अन्तरङ्गे सदा सर्वदा तादृशचिन्तनं भवति. तत् प्राप्तव्यम्, एतत् प्राप्तव्यम्, उद्योगविषये चेत् इतोपि प्रगतिः भवेत्, इतोपि स्थानम्, इतोपि उन्नतं प्राप्नोमि, अथवा अन्य यत्किमपि विषये बिस्नेस् किमपि व्यापार कार्यं किमपि करोति इति चिन्तयतु, तस्य वर्धनमहम् एतादृशरीत्या करिष्यामि. इदानीं केवलं ग्रामे एव अस्ति, अग्रे समीपनगरं प्रति अपि अहम् एतस्य व्याप्तिं करोमि. एवम् अधिकम् चिन्तनम् अभीष्टं, तदपि मनसि किं किं भवति तत् सर्वम् अहं प्राप्नोमि इति चिन्तनं भवति. अनन्तरम् इदमस्ति इदमपि मे, इदानीम् एतावत् पर्यन्तं मम समीपे अस्ति, तदपि वयं मध्ये मध्ये चिन्तयामः खलु, एतत् मम, तत् मम, एतत् मम अस्ति, इतोपि अहं सम्पादयामि, अग्रे अग्रे अपि अधिकं सम्पादयामि इत्यादि चिन्तनं बहु अत्यन्तं सामान्यमिव भवति किल यदा वयं पठामः. किन्तु भगवद्गीतायाः वैशिष्ट्यम् अपि तदेव. अग्रे इदानीं द्वितीय अध्याये, तृतीय अध्याये, चतुर्थे, पञ्चमे, सर्वं नवम अध्यायपर्यन्तं किं कृतवन्तः, तत्त्वानां बोधनं कृतवन्तः. तद् कस्यापि जीवनेन सह तस्य अन्वयः कुत्र भवति इति अस्माभिः बहु चिन्तनं करणीयं भवति. किन्तु इदानीं यदा अन्तिम भागं प्रति यदा गच्छामः, साक्षात् जीवने किं किं करणीयं तस्य बोधनं कुर्वन्नस्ति. एतत् सर्वैः एकवारं वयम् उपविश्य चिन्तयामः चेत् अस्माकं सर्वेषाम् अन्तरङ्गं कथमस्ति इति वयम् अवगन्तुं शक्नुमः. ह्यः पर्यन्तं किं किम् अहं सम्पादितवान् तत् सर्वं ममैव, इदानीं यद्यदस्ति तत् सर्वं वयं विचारयामः. मम एतदस्ति तदस्ति, एतत् सर्वं सदा सर्वदा अस्माकं जीवने चलति एव. तदनन्तरं किं तत्रापि समाप्तं वा, एतावदां सम्पादितवान्, एतावदस्ति, पर्याप्तम् इति विचिन्त्य तत्र आनन्दस्य अथवा सामान्य लौकिक सन्तोषः तद्वा भवति वा न, इतोपि मनसि भिन्नं भिन्नम् आगच्छति. एकैकस्य भवन्तः चिन्तयन्तु, एकैकः तदर्थं किं किं कुर्वन्ति. जीवने कदापि न करणीयं तादृशानि कार्याणि अपि कृत्वा
पुनः पुनः सम्पादयितुं ते प्रयत्नं कुर्वन्ति मनसि विद्यमान इच्छाः सन्ति खलु तत्र तस्य पूरणार्थं पुनः पुनः सः प्रयतमानः भवति तत् बहु विचित्रमेव इति वयम् अवगन्तुं शक्नुमः यदा वयं चिन्तयामः चिन्तने वयम् अवगन्तुं शक्नुमः एतत् बहु अद्भुतकरमस्ति एतावदस्ति इति समापयति वा न अथवा यद्यदस्ति तत् पुनः किमर्थं चिन्तनीयमस्ति एतत् मम एतत् तस्य एतत् अन्यस्य इत्यादि चिन्तनानि किमर्थमस्ति अथवा इतोपि अहं यद्यद् मनसि अभिलाषरूपेण भवति तत्सर्वमपि सम्पादयामि इति किमर्थं चिन्तयति कस्यापि उत्तरं वयं वक्तुं न शक्नुमः एकैकस्य अन्तरङ्गविषये एव एवं सर्वं वदन्नस्ति तस्मात् अस्माभिः तस्य चिन्तनं करणीयमस्ति इदमद्य मया लब्धम् इदं प्राप्स्ये मनोरथम् इदमस्तीदमपि मे भविष्यति पुनर्धनम् पश्यतु एतस्य शाङ्करभाष्ये भगवत्पादैः किमुक्तम् इत्यपि वयं पश्यामः एतस्य सामान्यार्थः अस्माभिः चिन्तितः अद्य पर्यन्तं यद्यदस्ति एतत् सर्वं मम इति एकचिन्तनम् एतावत् अहं प्राप्तवान् इति प्रथमचिन्तनम् इतोपि मम अभिलाषः अस्ति खलु मम मनसि किं किमस्ति प्राप्तव्यम् इति तत्सर्वमहं प्राप्स्यामि इति चिन्तनम् अनन्तरम् इतोपि बहुविधकार्याणि मम एव अधीने पुनः भविष्यति इत्यपि चिन्तनम् अधिकतया भाष्ये किमपि विशेषरूपेण दत्तं नास्ति तदापि प्रत्येकं पदस्य तत्र भाष्ये कः अर्थः अस्ति इति वयम् एकवारं चिन्तयितुं शक्नुमः इदं द्रव्यम् अद्य इदानीं मया लब्धम् इदं किल इदम् अद्य मया लब्धम् इति अस्ति किल तत्र आचार्यः वदति इदं द्रव्यम् इति अर्थं ददाति इदं द्रव्यम् इदानीम् अहं प्राप्तवान् इदं द्रव्यम् इदानीम् अस्ति एक निमेषः इदं द्रव्यं यद् मम हस्ते अस्ति तदेव सः इदं द्रव्यम् इति भाष्ये अर्थं दत्तमस्ति इदं द्रव्यम् अद्य इदानीं मया लब्धम् यद्यदस्ति तत्सर्वम् इत्यर्थः केवलं धनम् इति नास्ति सर्वधनम् एव सर्वविधधनम् इत्यर्थः सर्वविधद्रव्यम् इत्यर्थः इदम् अन्यत् प्राप्स्ये मनोरथम् इत्युक्ते मनोरथम् इत्युक्ते मनस्तुष्टिकरम् इति मनसः सन्तोषः भवेत् तस्य प्राप्ति कारणेन इत्युक्ते तस्य उपरि इच्छा अस्ति इत्यर्थः तादृशानि बहूनि वस्तूनि प्राप्स्ये मनोरथम् मनस्तुष्टिकरम् सर्वमपि इतोपि अहं प्राप्स्यामि इति इच्छा इदं च अस्ति इदमपि मे भविष्यति इदं च अस्ति इत्युक्ते इदं मम हस्ते अस्ति श्लोके अपि तदेव दत्तमस्ति
तदेव भाष्येऽपि अस्ति इदं च अस्ति इदमपि मे भविष्यति आगामिनि संवत्सरे पुनः धनं तेन अहं धनी विख्यातो भविष्यामि इति भाष्ये दत्तमस्ति। इत्युक्ते कः अर्थः? यद् पूर्वं यदस्ति तत्सर्वम् इदं द्रव्यम् एतत् सर्वं लब्धमस्ति एतत् सर्वं मम हस्ते अस्ति इति एकचिन्तनम् इदम् अन्यत् प्राप्स्ये मनोरथं मनस्तुष्टिकरं यद्यदस्ति मनसि सन्तोषः भवति अभिलाषः अस्ति तत्सर्वमपि अहं प्राप्स्यामि इति एकचिन्तनमस्ति। इदं च अस्ति तदपि वर्तमाने एतावत् हस्ते अस्ति यद्यद् द्रव्यम् अस्ति तत्सर्वमपि चिन्तयति। इदमपि भविष्यति आगामिनि संवत्सरे संवत्सरे इत्युक्ते आगामि सन्दर्भे इत्यर्थः। आगामि वर्षे वा तदनन्तरवर्षे वा अग्रे अहम् एतत् सर्वमपि सम्पादयामि इत्यर्थः। पुनः धनं तेन किं भवति? अहं धनी भवामि इति स्वयम् एकचिन्तनं भवति। एवम् अहं विख्यातः भवामि। धनी भवति चेत् एतावत् द्रव्यमस्ति चेत् कः लाभः? एतत् सर्वमस्ति चेत् कोऽपि कस्यापि आनन्दः भवति वा? किमपि न भवति। किन्तु किं भवति? अहम् एतेन सर्वत्र प्रसिद्धः भवामि इति जनाः तादृशमेव किल एकपर्यन्तम् एका सीमा इति चिन्तयतु। अतः यावत् पर्यन्तं सम्पादनीयम् इति सः सम्पादितवान् तदनन्तरं सः सन्तोषेण उपविशति वा? न। तदनन्तरं मम एतत् सर्वमस्ति इति सर्वत्र मम एव एतत् इति प्रदर्शयितुं सः प्रयत्नं करोति। तत्र कथं तस्य प्रकटनानि अड्वर्टैस्मेण्ट् इति वयं वदामः किल तत्सर्वं दातुं शक्यते। तदर्थम् एतत् मम अस्ति तत्र नाम लेखनं कृत्वा स्थापयामः अथवा एषः कार्यक्रमः मया एव तस्य किं वदामि धनदानं सर्वं कृतम् इति तदर्थं तत्र पोस्टर् स्थापयन्तः जनाः भवामि। भिन्नभिन्नरीत्या कथम् एतत् सर्वं मम अस्ति इति विख्यातः भवितुमपि ते पुनः प्रयत्नं कुर्वन्तः भवन्ति। विख्यातो भविष्यामि अहं धनी अस्मि इति अहं स्वयं महापुरुषः एव इति स्वयम् अहम् अस्मि इति सः विख्यातो भविष्यामि इति विचिन्त्य बहूनि कार्याणि चिन्तयन् भवति। तादृशरीत्या एव तस्य जीवनम् अग्रे गच्छति। अथवा पश्यतु धनमस्ति तद् अस्ति चेत् भवतु तत्र कापि चिन्तनस्य आवश्यकता नास्ति। धनमस्ति विद्यमानधनेन वयम् अग्रे जीवनं सम्यक् कुर्मः इति केऽपि चिन्तयन्ति वा? न। तत् पुनः पुनः कथं वर्धयितुं शक्नुमः इतोपि कथं प्राप्तुं शक्नुमः इति सर्वदा चिन्तनं भवति। तादृश यावदस्ति तत्र सन्तृप्तिः भवति चेत् किं भवति? तत्र आनन्दः भवति जीवने। किन्तु तद् न भवति। तत्र मनः किं करोति? इतोपि नूतनतया तत् प्राप्तव्यम् एतत् प्राप्तव्यम् अन्यत् प्राप्तव्यम् इत्यादि चिन्तनानि तत्र भवति। तादृशचिन्तनानि भवन्ति इति कारणेन पुनः पुनः सः तस्मिन् प्रवृत्तः भवति। कर्मणि एव निरतः भवति। ततोपि केवलं तत्रापि न समापयामि इति व्याख्याने भाष्ये भगवान् वदति अहं धनी अस्मि इति सर्वत्र विख्यातः भवेत् सर्वत्र प्रसिद्धिः भवेत् सर्वत्र सर्वैः तद् ज्ञातव्यं भवेत्। तदर्थं किं किं करणीयम् इति प्रयत्ने अपि सः अग्रिमजीवनस्य व्यापनं करोति इति शाङ्करभाष्ये तेन दत्तमस्ति। तदा वयम् अग्रिमं श्लोकं पश्यामः।
सामान्यम् एव वयं सर्वेपि चिन्तयितुं शक्नुमः अस्माकम् अन्तरङ्गे सर्वत्र सर्वदा एतादृशचिन्तनानि चलन्ति किन्तु वयं तादृशचिन्तनानि न कुर्मः वयं कुत्र व्यापृताः भवामः एतावदस्ति इति विषये इतोपि सम्पादनीयम् इति विषये अनन्तरम् एतत् सर्वं मम अस्ति इति कथं विख्यातः अहं भवामि इति चिन्तने एव जीवनं तिष्ठति इति कारणेन तत्र आनन्दः सन्तोषः समाधानं कदापि न भवति तत्सर्वं भवितव्यं चेत् किम् आवश्यकम् इति वदति यदस्ति तत्र सन्तुष्टः भवतु एतावदस्ति अस्ति अस्ति इति चिन्तनीयं न एतत् सर्वं मम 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 इति चिन्तनीयं नास्ति सर्वं भवतु सर्वं काले कदाचित् आगच्छति कदाचित् गच्छति किन्तु तत्र एव चिन्तनस्य आवश्यकता नास्ति तदेव जीवनस्य लक्ष्यम् इति न भवेत् विख्यातेन भवितव्यम् इति चिन्तनं न भवेत् अथवा धनप्राप्तिविषये एव इतोपि सम्पादनविषये एव चिन्तनं न भवेत् इत्यादि स्वजीवने ततः किं किं स्वीकरणीयं तादृशरीत्या अस्माभिः स्वीकरणं करणीयं ततः अग्रिमः श्लोकः अस्ति असौ मया हतः शत्रुर् हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी पश्यतु प्रथम एक स्तर विषये उक्तवन्तः चिन्तनस्य ततोपि तादृशानि चिन्तनानि भवन्ति चेत् कः दोषः इत्येव वदति तादृशानि चिन्तनानि भवन्ति चेत् अग्रे किं किं भवति असौ मया हतः शत्रुः हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी श्लोकं भवन्तः अपि पठित्वा पश्यन्तु असौ मया हतः शत्रुर्हनिष्ये चापरानपि ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी पदच्छेदः असौ असौ एव मया हतः शत्रुर्हनिष्ये शत्रुः हनिष्ये शत्रुः हनिष्ये च अपरान् अपि चापरानपि च अपरान् अपि ईश्वरोऽहमहम् ईश्वरः अहम् अनन्तरम् अहं भोगी सिद्धोऽहं सिद्धः अहं बलवान् सुखी अहं बलवान् अस्मि अहं सुखी अस्मि इत्यादि चिन्तनानि असौ मया हतः शत्रुः हनिष्ये च अपरान् अपि ईश्वरः अहम् अहं भोगी सिद्धः अहं बलवान् सुखी पदानि असौ इत्युक्ते ते मया इत्युक्ते तत्रापि मया सम्पादितम् इत्यर्थः मया इत्युक्ते अहम् अथवा अहं कृतवान् अत्र हननविषये वदति नाशविषये वदति पूर्वं सम्पादनविषये उक्तवन्तः अत्र पुनः केवलं सम्पादनकार्यं न एतदपि हतः मारितः अहमेव मारितः अहं तं मारितवान् इति चिन्तयति शत्रुः इत्युक्ते वैरी मम शत्रोः हननमहं कृतवान् तस्य नाशमहं कृतवान् तत्रापि जनाः सन्तोषम् अनुभवन्ति खलु एकः मम शत्रुः अस्ति इति चिन्तयति चेत् तस्य एकैकपराजये अपि वयम् आनन्दम् अनुभवामः तत् पराजयं
यदस्ति तादृश हननं यदस्ति तत्सर्वम् अहमेव कारितवान् इत्यपि स्वयं चिन्तयति। मम कारणेन एव मम अहमेवं कृतवान् इति कारणेन सः तद् न प्राप्तवान्, अहमेवं कृतवान् इति कारणेन तस्य नाशः जातः इत्यादि। शत्रुः यः अस्ति, वैरी यः अस्ति, तस्य एकैक विषये अपि तस्य हननं कर्तुं प्रयत्नं करोति, तत्र सन्तोषः भवति इति सः चिन्तयति। हनिष्ये च मारयामि च अपरान् अन्यान् अपि एतादृशरीत्या अहं सर्वेषां पराजयं कारयामि, सर्वेषाम् उपरि अनन्तरम् अहम् आगच्छामि। यत्किमपि स्थानं वा भवतु, धनं वा भवतु, यत्किमपि वा भवतु, तत्सर्वम् अन्येषाम् अस्ति चेत् तान् सर्वान् अपि ततः निष्कासयामि, तदनन्तरम् अहं तत्र गत्वा उपविशामि, अहं तत्सर्वं प्राप्स्यामि इति चिन्तनम्। ईश्वरः अहम्, अन्ततो गत्वा किं भवति, अहमेव एतत् सर्वं कृतवान्, अहमेव ईश्वरः इत्युक्ते अहमेव तावत् पर्यन्तं यदा वयं गच्छामः वयं न अवगच्छामः एव, अन्ततो गत्वा हिरण्यकशिपुः इव भविष्यति किम्, अथवा हिरण्याक्षः इव भवति। प्रथमं तस्य नेत्रं सर्वं हिरण्ये एव, एतत् सर्वम् ऐश्वर्यं द्रव्यम् एतत् सर्वं मम भवेत् मम भवेत् मम भवेत् इत्यादि चिन्तनं भवेत्। रावणः कोऽपि भवतु, अन्ततो गत्वा किमस्ति, पुष्पक विमानं वा भवतु, कुबेरस्य धनं वा भवतु, अन्यान्य स्थानेषु विद्यमान इन्द्रलोके विद्यमानवस्तूनि वा भवतु, सर्वमपि मम एव भवितव्यम् इति चिन्तनं भवति स्वाभाविकतया। तदनन्तरं किं भवति, अहमेव एतस्य सर्वस्यापि अधिपः, अन्य कोऽपि अधिपः नास्ति इति चिन्तनं भवति। तदा अहम् ईश्वरः इति चिन्तनं भवति। अहं भोगी, ऐश्वर्यम् अहम् अनुभवामि इति, अनन्तरम् अहं सर्वसिद्धियुक्तः अस्मि, मया सर्वमपि कर्तुं शक्यते इति अर्थः। मम धनमस्ति, मम ऐश्वर्यमस्ति, मम प्रतापः अस्ति, मम स्थानमस्ति, तस्मात् अहं यद्यद् चिन्तयामि तत्सर्वमपि अहं कर्तुं शक्नोमि इत्यादि चिन्तनानि भवति। बलवान्, अन्ततो गत्वा अहमेव शक्तिमान्, शरीरविषये अपि सर्वविषये अपि अहमेव शक्तिमान् अस्ति, अहं सुखी अस्मि इत्यादि चिन्तनं भवति। इतोपि अग्रे अपि कानिचन कार्याणि भवन्ति इति मन्ये, तदेव श्लोके अत्र समापनं कुर्वन्ति, पश्यामः। असौ मया हतः शत्रुर्हनिष्ये च अपरानपि, ईश्वरोऽहमहं भोगी सिद्धोऽहं बलवान् सुखी। अन्वयः कथं भवति, असौ शत्रुः मया हतः च अपरानपि अहं हनिष्ये, अहम् ईश्वरः, अहं भोगी, अहं सिद्धः, बलवान्, अहं सुखी, एतादृश रीत्या अन्वयः भवति। सामान्यार्थः, एते मम वैरिणः, पश्यतु, एते मम शत्रवः इति चिन्तयन्ति, तान् अहं मारितवान्। अग्रे च ये मम वैरी भवति, ये सर्वे मम वैरिणः भवन्ति, तान् अपि अहं मारयामि। एतत् सर्वं कथं भवति इति भवन्तः चिन्तयन्ति किल। इदानीं मम एव स्थाने, मम उद्योगे मम उपरि एकः स्थानं प्राप्तवान् इति चिन्तयतु। तत् स्थानम् अग्रे अस्माभिः प्राप्तव्यमस्ति, इदानीं सः अस्ति इति कारणेन अहं न प्राप्तवान्,
तस्मात् सः मम वैरी अभवत्, अन्य किमपि कारणं नास्ति तत्र। तदापि तस्य स्थानस्य उपरि अथवा तस्य धनस्य उपरि अथवा भूमेः उपरि बन्धुमित्रादीनां मध्ये अपि भवति किल, ज्येष्ठानुजानां मध्ये अपि भवति खलु, पुत्र पिता एतयोः मध्ये अपि भवति खलु, पिता अन्यस्य कृते दत्तवान्, वस्तुतया तद् मया प्राप्तव्यमासीत् इति चिन्तयति चेत् पितुः उपरि अपि वैर्यमागच्छति, यः प्राप्तवान् तस्य उपरि अपि द्वेषः भवति, तस्यापि मारणं करणीयं, तस्यापि हननं करणीयं, तस्यापि समापनं भवेत् इति चिन्तनमागच्छति। एवं सर्वं विचिन्त्य विचिन्त्य अहमेव ईश्वरः, अहं सिद्धः अस्मि, अहं भोगी च अस्मि इत्युक्ते अहमेव एतत् सर्वं भोक्तुम् अर्हः अस्मि, अहमेव एतत् सर्वम् अनुभोक्तुम् अर्हः इति चिन्तनम्। अनन्तरं मयि तादृशी सिद्धिः अस्ति इति चिन्तयति, अहम् एतत् कर्तुं शक्नोमि, तत् कर्तुं शक्नोमि, मम सामर्थ्यमस्ति, अहं राज्ये अहमेव प्रमुखः, अहं चिन्तयामि चेत् यत्किमपि कर्तुं शक्नोमि इति चिन्तनम्, अहं सिद्धः इति चिन्तयति। अनन्तरम् अहमेव बलवान् अस्मि, अहमेव ईश्वरः अस्मि, अहमेव सुखी अस्मि इत्यादि बहुविधचिन्तनानि भवन्ति। केवलं शाङ्करभाष्ये अपि विशेषेण किमपि नास्ति, तदपि पश्यामः वयम्। असौ देवदत्तनाम मया हतो इत्युक्ते तत्र व्याख्यानसन्दर्भे एकं नाम स्वीकरोति, अहम् इति स्थाने देवदत्तः इति मम नाम इति चिन्तयतु। असौ देवदत्तनाम मया हतः, देवदत्तः इति नाम अस्ति एकस्य, तस्य हननम् अहमेव कृतवान्। दुर्जयः शत्रुः हनिष्ये च, इतोपि जयं प्राप्तुं बहु कष्टकरमस्ति, तादृश शत्रवः ये सन्ति तेषां सर्वेषां हननम् अहमेव करिष्यामि, अन्यान् वराकान् अपरान् अपि सर्वान् अहं मारयिष्यामि इत्यर्थः। किम् एते करिष्यन्ति? तपस्विनः सर्वदापि न, एते तपस्विनः एते प्रयत्नशालिनः ते किं कर्तुं शक्नुवन्ति? सर्वदापि ते तदेव कर्तुं शक्नुवन्ति। मत्तुल्यः अस्ति, मत्तुल्यः अन्यः, अन्य कोऽपि मम तुल्यः नास्ति। तस्मात् कीदृशचिन्तनम् आगच्छति? ईश्वरः अहम्, अहं भोगी, सर्वप्रकारेण च सिद्धः, अहं सम्पन्नः, पुत्रैः पौत्रैः पितृभिः नप्तृभिः, न केवलं मानुषः, अहं बलवान् अस्मि, सुखी अस्मि, अहमेव अन्ये च भूमिभाराय अवतीर्णाः, अन्ये सर्वे भूमिभाराय अवतीर्णाः, अहम् एकः एव एतत् सर्वं प्राप्तुं जन्म प्राप्तवान्। इति चिन्तनमागच्छति। एकवारं पठामि। असौ देवदत्तनाम मया हतो, दुर्जयः शत्रुः हनिष्ये च, अन्यान् वराकान् अपरान् अपि किम् एते करिष्यन्ति तपस्विनः? सर्वदा अपि न अस्ति मत्तुल्यः, ईश्वरः अहम्, अहं भोगी, सर्वप्रकारेण च सिद्धः, अहं सम्पन्नः, पुत्रैः पौत्रैः न केवलं मानुषः, अहं बलवान्, सुखी च अहमेव, अन्ये तु भूमिभाराय अवतीर्णाः इति भाष्ये भगवान् तस्य विवरणं करोति। एकैकं स्वीकृत्य अस्माकं जीवने कथं कथं चिन्तनमागच्छति तादृशरीत्या सः विवरणं कृतवान्। असौ मया हतः शत्रुर् हनिष्ये चापरानपि, ईश्वरोऽहमहं भोगी,
सिद्धोऽहं बलवान् सुखी इति श्लोकः। वयम् अत्र समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् कश्चित् दुःखभाग् दुःखभाग् भवेत्। ॐ ॐ शान्ति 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 शान्तिः। धन्यवादः महोदय। सर्वेषां धन्यवाद धन्यवादाः। धन्यवादः सर्वान् महोदय। महोदय। प्रणमामि। धन्यवादः। नमो नमः। नमो नमः। धन्यवादः। पुनर्मिलामः। धन्यवादः महोदय। नागराज न्यूयॉर्क से वदामि, न्यूयॉर्क नगर से क्वींस बरोबर धन्यवादः महोदय, सम्यक् स्मरामि। धन्यवादः।